जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन जलबिन्दुनिपातेन क्रमशः क्रमशः पूर्यते पूर्यते घटः घटः स स हेतुः सर्वविद्यानां हेतुः सर्वविद्यानां धर्मस्य धर्मस्य च च धनस्य धनस्य च। च। जलबिन्दुनिपातेन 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 क्रमशः पूर्यते घटः क्रमशः पूर्यते घटः क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां स हेतुः सर्वविद्यानां स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। धर्मस्य च धनस्य च धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः जलबिन्दुनिपातेन क्रमशः पूर्यते घटः जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतुः सर्वविद्यानां धर्मस्य च धनस्य च।